ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। एकवारं मन्त्राणाम् उच्चारणं कुर्मः। एतस्य अध्यायस्य प्रथममन्त्रः। मिलित्वा कुर्वन्ति वा सर्वे? तस्मात् परं पश्यति नान्तरात्मन् कश्चित् धीरः पराचः कामाननुयान्ति बालाः अथ धीरा अमृतत्वं विदित्वा आत्मानं
एतद्वै यः इमं मध्वदं वेद। इमम् इत्युक्ते कम्? आत्मानम्। आत्मानं किं वेद? मध्वदं वेद। आत्मानम् इत्युक्ते किं? जीवम्। कथं तद्? अन्तिकात् मध्वदं वेद। किं तद्? भूतभव्यस्य ईशानम्। इत्थं वेद चेत् कः लाभः, किं फलम्? न ततः विजुगुप्सते। एतस्य सामान्यं पदार्थम् इत्यादिकं वयं दृष्टवन्तः इति चिन्तयामि। यः यः इत्युक्ते मुमुक्षुः, साधकः इति, अथवा पुरुषः। इमम् इमम् अर्थात् एतम्, अथवा इदमपि वक्तुं शक्यते। इदमात्मचैतन्यम् अथवा एतम् आत्मानं। मध्वदम्। मध्वदम् इत्युक्ते कर्मफलभुजम् अथवा प्रमाता। प्रमातारं द्वितीयान्तमस्ति, अतः प्रमातारं। वेद इति क्रियया अत्र द्वितीयान्तं भवति कर्मपदेन। प्रमातारं कर्मफलभुजम्। जीवम्। जीवम् इत्युक्ते देहधारिणम्। आत्मानम्। आत्मानम् इत्युक्ते स्वात्मानं, स्वम्। अन्तिकात्। अन्तिकात् इत्युक्ते समीपे, समीपतः। कथं तद्? अन्तर्वर्तित्वेन। इत्युक्ते अहमेव तद् इति। एवं भूतभव्यस्य, भूतभव्यस्य अर्थात् कालत्रयस्य, कालत्रयं तद्, तस्य कालत्रयस्य ईशानम्। ईशानम् अर्थात् ईशितारम्। ईशिता इत्युक्ते अंतर्यामी, अंतर्यामिनम्। एवं अंतर्यामित्वेन अहमिति वेद विजानाति। ततः न विजुगुप्सते। विजुगुप्सा इत्युक्ते आत्मनः संरक्षणम् इति जुगोपनम्, विजुगुप्सा। एवं नेच्छति इति। एतद्वै तत् इति पूर्वसम्बन्धः आहत्य अर्थः कः इत्युक्ते सर्वान् मन्त्रान् यदि पश्यामः तर्हि प्रतिमन्त्रम् आत्मानं वयं कथम् अहम् इति इत्युक्ते अहम् इति बोधेन, अहम् आत्मा इति बोधः कथं प्राप्तव्यः? तर्हि अहम् इति पदेन यदा यदा देहेन्द्रियाणाम् उपयोगः क्रियते, अर्थात् तादात्म्यं प्राप्य व्यवहारः भवति, इत्युक्ते अहं प्रमाता इति प्रतिविषयकम् एकैकं ये विषयाः सन्ति तेषां सर्वेषां विषयाणाम् अहमेव प्रमाता भवामि। यदा प्रमाता भवामि तदा प्रमाता एवं चेत् प्रमेयं किमपि अन्यदेव भवति। यदा प्रमेयम् अन्यद् भवति, प्रमाता अन्यद् भवति, प्रमा च अन्यद् भवति। एवं तस्य भेदं दृष्ट्वा अस्माभिः अवगन्तुं शक्यते यत् प्रमातृत्वं कदाचित् इन्द्रियादिषु यत् दृश्यते
तानि इन्द्रियादीनि अपि प्रमेयत्वेन विषयत्वेन भवन्ति। अतः अहं प्रमाता इति यदा अवगम्यते तदा तत्र प्रमातृत्वेन अयमारोपः मयि यत् क्रियते तस्यापि किंचन कारणं वर्तते। तत् कारणं किमस्ति? अंतःकरणम् इति। एवं शनैः शनैः कृत्वा आत्मनः बोधः। इदानीम् एवं पश्यामः चेत् विश्वस्य सर्वेपि विषयाः यं कमपि विषयम् अधिकृत्य, इत्युक्ते प्रतिविषयं बोधः। अतः प्रतिबोध विदितं मतम् इति आगच्छति केनोपनिषत्सु। आहत्य एवं एकैकमपि अंशं जगतः एकमपि अंशं यदि स्वीकृत्य पश्यामः तदा अस्माभिः एतदेव अवबुध्यते यत् सर्वेषामपि यत् मूलमस्ति, यस्मात् कारणात् सर्वविध व्यवहारः संभवति, सर्वविषयाणां बोधः संभवति, सर्वविषयाणां रसादि ज्ञानं रसप्राप्तिः संभवति, सर्वं यत्किमपि संभवति तत्सर्वं तस्य मूलं किमस्ति? इदमात्म चैतन्यमेव इति। एवं एकैकम् अंशं स्वीकृत्य श्रुतिः अत्र अस्मान् बोधयन्ती अस्ति, उपवदन्ती अस्ति। यतो हि एकमपि अंशं यदि पृथक् चिन्तयति तर्हि आत्मनः अवबोधः नैव जातः इति अस्माभिः अवगन्तव्यम्। अतः आरम्भतः पश्यामः चेत् मूलं कारणं किं दत्तमासीत्? इमानि एतानि सर्वाणि अपि इन्द्रियाणि बाह्य प्रवृत्तिकानि सन्ति। बाह्या प्रवृत्ति वर्तते। तस्मात् कारणात् एव अंतरात्मानं प्रति दृष्टिः न गच्छति। अतः बाधकं तत्र दृष्टम् अथवा दर्शितम् इन्द्रियाणां बहिर्गमनमिति। इन्द्रियाणि बहिर्गत्वा किं कुर्वन्ति? विषयप्राप्तिः, विषयाणाम् आनयनम्। अतः विषयाः अपि बाधकरूपेण सन्ति। किं बाधकम्? यतो हि जगतः भिन्न भिन्न विषयाणाम् एव विषयेषु एव बुद्धिः रमते। अतः अहं स्वयं स्वात्मानम् अवबोद्धुं न शक्नोमि, अंतरात्मानं प्रति गतिः नास्ति। अतः ततः आरभ्य एकैकरसानाम् आस्वादनं यः करोति सः न केवलं जागृत अवस्थानां सर्वव्यवहारं यः करोति सः स्वप्ने अपि सर्वं व्यवहारं यः करोति सः सुषुप्तौ किंचनपि एकमपि व्यवहारं न करोति सः। एवं सर्वव्यवहारकर्ता अथवा सर्वव्यवहाराणाम् अकर्ता, जागृदादिषु सर्वव्यवहाराणाम् अनुभविता अथवा स्वप्ने एकस्यपि व्यवहारस्य अनुभवः नास्ति, तथापि अनुभविता अस्ति। सुखेन अहम् अस्वाप्सम् इति वदति, अर्थात् अनुभवः अस्ति परन्तु अनुभवं कर्तुं विषयाः न सन्ति। एवं एकैकम् अंशं स्वीकृत्य श्रुतिः अत्र बोधयन्ती भवति। अन्ततो गत्वा अत्र पंचमे मंत्रे अपि श्रुतिः एतमेव अंशं दर्शयति। इदं मध्वदं य इमं मध्वदं मध्वदं। भाष्यं पश्यामः एकवारं। भाष्यम् अवशिष्टमासीत्, अन्यत् सर्वं जातमासीत्। यः किं च किंच इति संगतिः अस्ति। किंच इति पदेन अग्रे इतोपि इत्युक्ते
अतिसूक्ष्मत्वात् दुर्विज्ञेयम् आत्मानं मत्वा पुनः तदेव बोधयति श्रुतिः इति किञ्च इत्यस्य अर्थः। यः कश्चित् इमं मद्वदं कर्मफलभुजम् यः कश्चित् मद्गतं जीवं प्राणादिकलापस्य धारयितारम् आत्मानं वेद विजानाति अन्तिकात् अन्तिके समीपे समीपे ईशानम् ईशितारम् ईशितारम् भूतभव्यस्य कालत्रयस्य ततः तद्विज्ञानात् ऊर्ध्वम् आत्मानम् न विजुगुप्सते न गोपयितुम् इच्छति अभयप्राप्तत्वात् यः यः अर्थात यः कश्चित् इत्युक्ते अहं भवान् भवति, परन्तु यः कश्चित् इति एतस्य अर्थः अस्ति यः एतम् आत्मानम् अवबोद्धुं प्रयत्नरतः कोऽहम् इति। यः एतमात्मानं बोद्धुं प्रयत्नरतः नास्ति तस्य विषयः एव अत्र न प्रचलति। अतः तस्य सामान्यः अर्थः कः? मुमुक्षुः। मोक्षो में भूयादिति दृढ़ेच्छां प्राप्य तदर्थं सः आचार्यमुपगम्य उपनिषद अधीते पठति अध्ययनं करोति। एवं एतादृशाः ये सन्ति ते एव यः कश्चित् तेषु इत्युक्ते अध्ययनक्रमे वर्तमानेषु विद्यमानेषु यः कश्चित् एतावद् अवगतवान् अस्ति। किम् अवगतवान् अस्ति? इमं मध्वदम् इत्युक्ते कर्मफलभुजम्, कर्मफलभोक्ता। कर्मफलभोक्ता कः? यः कर्म कर्ता सः कर्मफलभोक्ता इति वेदांत सिद्धांतानुसारम्। पुनः अन्य सिद्धांतान् ग्रहीतुं गच्छामः चेत् कुत्रचित् एवमपि अस्ति, कर्मकर्ता इति पृथक् कर्मभोक्ता इति पृथक्। कर्मकर्ता इति प्रधानः इत्युक्ते तत् प्रधानपुरुषभेदेन, प्रधानः इत्युक्ते देहेन्द्रिय कार्यकरण संघातः कर्मणां कर्ता अस्ति, आत्मा कर्मफलभोक्ता अस्ति। एवं कथं भवितुमर्हति? कार्यं नीलभगिनी करोति, अनन्तरं तस्य फलं सोनाली भगिनी भुङ्क्ते। एवं तु न शक्यते। यः कार्यं करोति सः एव भुङ्क्ते खलु। अतः वेदांत सिद्धांतानुसारेण किमुच्यते? कर्मकर्ता एव कर्मफलभोक्ता भवति, सर्वकर्मणां फलं तत्समीपमेव गच्छति। अतः यः कर्मफलभोक्ता अस्ति सः कर्मफलभोक्ता स्वम् इत्युक्ते जीवत्वेन अत्र यदुच्यते जीवः, सः जीवः इत्युक्ते प्राणादिकलापस्य धारयिता। तं प्राणादिकलापस्य धारयितारम्। जीव प्राणधारणे धातुः अस्ति, क्रियापदमस्ति, तदधिकृत्य जीवः इति पदं प्राप्यते। अतः जीव शब्दस्य अत्र व्याख्या क्रियते। जीवः इति कथनेन चैतन्यमेव भवति। जीवः इति कथनेन अपि चैतन्यमेव अस्ति।
अतः जड़ चेतनत्वेन यदा भेदः अवलोक्यते तदा तदेव दृश्यते तस्मिन् यथा वृक्षादिषु अपि चेतनता अस्ति चैतन्यमस्ति अतः जीवः अस्ति इति सिद्धान्तत्वेन उच्यते यतो हि ते वृक्षादयः अपि श्वसनादि क्रियां कुर्वन्ति अतः श्वसनादि क्रिया कथं संभवति प्राणात् प्राणेभ्यः एव अतः प्राणादिकलापस्य धारयिता यः अस्ति प्राणादिकलापस्य धारयिता यः अस्ति सः एव अत्र जीवरूपेण उक्तः इति तात्पर्यम् प्राणादिकलापस्य धारयिता कः अस्ति स्वयमात्मा आत्मा स्वयमेव चैतन्यं ब्रह्मात्म तत्त्वं तदेव प्राणादिकलापस्य धारयिता इति अत्र उच्यते अतः एवं एतादृशं स्वात्मानं आत्मानं यः वेद वेद इत्युक्ते विजानाति कथं विजानाति यथा अहं भवन्तं विजानामि तथा भवान् मां विजानाति तथा लतादिषु एषा लता चैतन्यं वर्तते तस्मात् जीवः इति अयं वृक्षः वृक्षेषु अपि जीवः भवति आत्मा भवति न कर्तयतु इति तथा तथा बोधः अपि अस्ति परन्तु जीवेषु सर्वे अर्थात् वृक्षादिषु सर्वत्र विद्यमानेषु जीवरूपेण यः उच्यते मयि त्वयि अपि विद्यमानेषु यः जीवः इति कल्प्यते सः जीवः ब्रह्म चैतन्यमेव इति सामान्यबोधः अस्ति परन्तु तदपि अत्र कथं बोद्धव्यम् अहं जीवत्वेन इदानीं यद् अवगन्तुं प्रयासं करोमि अवगच्छामि वा इति सः जीवः इत्युक्ते सः एव आत्मा ब्रह्म चैतन्यम् इति इत्युक्ते अहं कश्चन भिन्नः सः कश्चन भिन्नः इत्यपि नास्ति अथवा कुत्रचित् विद्यमानः इत्यपि नास्ति कथं तद् किंचिदपि मयि आत्मनि अथवा जीवे ब्रह्म चैतन्ये किंचिदपि अंतरं नास्ति किंचिदपि अंतरं नास्ति इत्युक्ते अहमेव अन्यथा किंचिदपि अंतरं भवति चेत् मयि त्वयि अंतरं तदपि किंचित् अंतरम् अस्ति इति वक्तुं शक्यते तथैव मयि मम इन्द्रियम् इन्द्रियाणि तत्र कियदन्तरम् अस्ति यथा मयि त्वयि अन्तरं वर्तते तथा मयि मम इन्द्रियादिषु अन्तरम् अस्ति वा नास्ति तथा मयि मम इन्द्रियादिषु अपि दिषु अन्तरं नास्ति इत्युक्ते अहं यदा वदामि तदा देहं त्यक्त्वा अहं वदन् अस्मि वा तथापि अन्तरम् अस्ति यतो हि नाहं देहः नाहं मनः नाहं बुद्धिः इति बोधः अस्ति चेत् अत्र देहादिभ्यः आत्मनः च द्वयोः मध्ये भेदः दृश्यते अन्तरम् अस्ति अतः किंचिदपि अंतरं नास्ति इति उच्यते चेत् अहं ब्रह्मात्म चैतन्यं यद् प्रमातृत्वम् इत्यादिकं यत्किमपि आरोपितम् अस्ति तत्सर्वं पृथक् एव परन्तु इदानीं यदा अहं विचारं करोमि कार्यकरण संघातम् अधिकृत्य विचारं करोमि इदानीं यदा अहं चिन्तयन्नस्मि पठन्नस्मि शृण्वन्नस्मि उपदेशं प्राप्नुवन्नस्मि तदा मम कार्यकरण देहादि संघात सहितम् अहमस्मि अथवा तद् विना अहमस्मि तत्सहितम् अहमस्मि चेत् इदानीं मया स्वात्मानं कथं बोद्धव्यमस्ति
अन्तिकात् बोद्धव्यम् इत्युक्ते अत्र देहादिकार्यकरण संघाते विद्यमानः अपि अहम् एतस्य कार्यकरण संघातस्य यद्यपि नियन्ता अस्मि, अहमेव सर्व अनुभवानां यदि अनुभविता, सर्व व्यवहाराणां यदि व्यवहारकर्ता व्यवहर्ता इत्यादिकं यदि अहमेव अस्मि, तर्हि अयम् अहं स्वात्मानं कथम् अवगच्छेयमत्र? अहमेव इति सर्व कार्याणां कारणम् अहमेव। अतः एतदुच्यते अन्तिकात् इत्युक्ते समीपे, अन्तिके। ईशानम्, ईशानम् इत्युक्ते ईशितारम्। प्रत्येकमपि देहमधिकृत्य अहं मम स्वामी। अतः व्यवहारं कर्तुं न कर्तुं, अद्य निद्रा करणीया न करणीया, कुत्रापि गन्तव्यं न गन्तव्यम्, अहं निर्णयं कर्तुं शक्नोमि खलु। एवम् एकैकं देहमधिकृत्य एतस्य नियन्ता। समष्टि देहमधिकृत्य पश्यामः चेत् ईश्वरः नियन्ता। अतः एतस्य ईशितारं भूतभव्यस्य कालत्रयस्य च, भूतभव्यस्य कालत्रयस्य, भूतं भूतम् अर्थात् भूतकालः, भव्यम् अर्थात् भविष्यकालः। यदि भूतकालः भविष्यकालः उक्तः, कः वदति भूतकालः भविष्यकालः? यदि अहं वदन्नस्मि, भवती वदन्नस्ति, भवान् वदन्नस्ति, तर्हि भवान् भूतकाले भविष्यत्काले इति उक्तं चेत् कस्मिन् काले वदन्नस्ति? वर्तमानकाले। अतः वर्तमानकालः तत्र यदा वयं वदन्तः स्मः तदानीं तद् वर्तमानकालः विद्यते एव, तस्य कालस्य उल्लेखस्य आवश्यकता नास्ति। अतः कालत्रयस्य इत्यर्थः। अर्थात् एते त्रयः अपि ये कालाः सन्ति, तेषां सर्वेषामपि कालानाम् इत्युक्ते सर्वकालानामपि सर्वव्यवहाराणामपि सर्वेषामपि ईशिता अहमेव। मम कालानां यथा व्यष्टित्वेन समष्टित्वेन परमात्मा ईश्वरः इति, तस्य कालत्रयस्य एवं ईशितारम् आत्मानं यदा वेद, यदा सः जानाति, ततः तत् विज्ञानात्, ततः इत्युक्ते तद् विज्ञानात्, तेन ज्ञानेन ऊर्ध्वम् आत्मानम्, अर्थात् एवं विजानाति चेत् किम् अवगच्छति? आत्मा अन्यः इति। इत्युक्ते अहं किम् अवगतवान्? आत्मा एतादृशः अस्ति। कीदृशः अस्ति? कालत्रयस्य स्वामी, अर्थात् कालातीतः वा, इत्युक्ते कालादिकं सर्वमपि कल्पितमेव अस्ति। अतः सर्वकालानामपि यः स्वामी भवति सः महाकालः इति उच्यते। एवं चेत् महाकालः कः? शिवः। अहं तु नैव। अतः कालत्रयस्य स्वामी कश्चन अन्यः। एवमेव परमात्मा मयि उपविश्य किं करोति? अंतर्यामित्वेन मां यमयति। परमात्मा एव इंद्रियाणां स्वामी। एवम् अवगतं चेत् अहम् इति पृथक्, परमात्मा इति पृथक्। अहमपि चेतनः एव, परमात्मा अपि चेतनः एव इति अवगमनेन कार्यं न सिद्ध्यति। अतः उच्यते एवं कथम अवगतम्? तस्मात् ज्ञानात् किं प्राप्तम्? ऊर्ध्वम् आत्मानं
नास्ति एव तद विज्ञानात् ऊर्ध्वम् अपरम नैव आत्मा इति। अर्थात तेन ज्ञानेन किमस्ति अहमेव इति नान्यतिति। एवं ज्ञातं चेत न विजुगुप्सते, विजुगुप्सा नास्ति। अर्थात आत्मानं गोपयितुं नास्ति। सामान्यम् उदाहरणं यथा बहुवारम् उच्यते, कश्चन धनम् इच्छति स्म, वारं वारं दूरवाण्यां पृच्छति स्म, उत्तरं न दीयते स्म। सः गृहं प्रति आगतः इति ज्ञात्वा अनन्तरं किं वदति, अहं नास्मीति वदतु। अहं नास्मीति वदति चेत् आत्मानं गोपयितुम् इच्छति किल। किमर्थं गोपयितुम् इच्छति? तस्मात् दूरं गन्तुम् इच्छति इति। एतत्तु किमपि दातव्यम् इत्यस्मात् कश्चन आगतः, मारयितुम् आगतः, तदा आत्मानं गोपयितुम् इच्छति, रक्षणं प्राप्तुम् इच्छति। कुत्रचित् हिंसक प्राणिनः भवन्ति, तान् दृष्ट्वा तस्मात् रक्षणं कर्तुम् इच्छति। प्रकृत्या वृष्टिः अस्ति, तस्मादपि आत्मानं गोपयितुम् इच्छति। किमर्थम्? अहं क्लिन्नः भविष्यामि। एवं पश्यामः चेत् सर्वविध रक्षणं कदाचित् दूरगमनेन, कदाचित् वस्तुप्राप्ति द्वारा रक्षणं क्रियते, अथवा तस्मात् दूरं गत्वा रक्षणं क्रियते। शस्त्राणि समीपे स्थापयामः, अथवा कश्चन शस्त्रधारी अस्ति चेत् तस्मात् दूरं गच्छामः। हिंसक प्राणिनः सन्ति, वयं मारयितुं गच्छामः। किमर्थं? न चेत् एषः मां मारयति। बहवः सर्पान् दृष्ट्वा मारयितुं गच्छन्ति। किमर्थं? तेषां भयमस्ति। अतः जगतः प्रत्येकमपि व्यवहारं पश्यामः चेत् सर्वव्यवहारेषु भयमेव अस्ति। तस्मादेव उच्यते द्वितीयाद् वै भयं भवति। इदानीम् अद्वयः एकमेव आत्मा इति अवबुद्धश्चेत् येन केनापि, अनन्तरं नास्ति अन्यत् किमपि मां विहाय इति, तदानीं सः कुतः भयं प्राप्नुयात्? यदि भयं नास्ति तर्हि कुतः आत्मनः रक्षणम्, आत्मनः आत्मानं गोपायितुं प्रयासः इति। अतः गोपायितुं न इच्छति। कारणं किमस्ति? अभयप्राप्तत्वात्। यतोहि अभयं वै इति अवगतवान् भवति। अग्रे पश्यामः भाष्यं। यावद्धि भयमध्यस्थः मध्यस्थः अनित्यम् आत्मानं मन्यते आत्मानं मन्यते तावत् गोपायितुम् इच्छति आत्मानं। गोपायितुम् इच्छति आत्मानं। यदा तु नित्यम् अद्वैतम् आत्मानं विजानाति। यदा तु नित्यम् आत्मानं विजानीति। तदा किं कः कुतो वा गोपायितुम् इच्छेत्। तदा किं कः कुतो वा गोपायितुम् इच्छेत्। एतद्वै तदिति पूर्ववत्। यावत् हि भयमध्यस्थः। भयमध्यस्थः इत्युक्ते भयमध्ये अस्ति। भयमध्ये अस्ति इत्युक्ते आत्मानं न विजानाति। यदा आत्मानं विजानाति, कथं विजानाति? अहम् अमरणधर्म इत्युक्ते मरणरूपधर्मः, मरणादिक्रियाकलापादिकं सर्वं मयि नास्ति एव। अहं
देहम अधिकृत्य मरणं प्राप्स्यामि इति चिन्तनमासीत् एतावता मम। तस्मात् अहं मरणं प्राप्स्यामि इति चिन्तयामि स्म। इदानीं नाहं देहः। यदि कश्चन मारयति चेत् देहं मारयति, मां मारयितुं न शक्नोति। अनन्तरं कुत्र सः भयं कुर्यात्? नाहं देहः इति। इदानीम् अस्माभिः अवगन्तव्यं, देहमधिकृत्य औषधानि स्वीक्रियन्ते। किमर्थं? न चेत् मरणं भविष्यति। शल्यक्रियाः क्रियन्ते। किमर्थं? न चेत् मरणं भविष्यति। अमुकमेव भुज्यते। किमर्थं? न चेत् मरणं भविष्यति। परन्तु मरणं कस्य भवति? देहस्य। एवं यस्य एषः बोधः अस्ति सः मरणात् भयं प्राप्स्यति वा? नैव। हाँ, परन्तु एतस्य तात्पर्यम् एवमपि नास्ति। इदानीं मया एतदुक्तम्, अतः औषधं न गृहीतव्यम्। इदानीं मया एतदुक्तम्, अतः यदि उदरे शिला पाषाणः वा किमपि अस्ति, अश्मरिः अस्ति अथवा कश्चन रोगः अस्ति, तदा शल्यक्रिया न कारणीया। यतो हि यावत् प्रारब्धमस्ति तत्र स्थातव्यमस्ति। स्थातव्यमस्ति इत्युक्ते देहः स्वस्थतया तिष्ठेत्, न चेत् देहमधिकृत्य अहमपि सम्यक् उपवेष्टुं न शक्नोमि, परिवारजनाः अपि सुखेन स्थातुं न शक्नुयुः। अतः यद्यपि बोधः अस्ति तथापि गुलिका स्वीकृता चेत् देहार्थं स्वीकृता अस्ति, देह स्वस्थतायै अस्ति इति बोधेन गुलिका अपि स्वीकरणीया, चिकित्सा करणीया देहस्य। तदेव अस्ति वास्तविकं वेदान्तिक ज्ञानम्। अन्यथा किमस्ति? अहम् एकवारं वेदान्तं ज्ञातवान्, अनन्तरं किं करणीयमस्ति? गृहं पातनीयम्। किमर्थं? गृहस्य का आवश्यकता? मम गृहम् अहं पातितवान्, अनन्तरं प्रतिवेशी गृहमपि पातनीयं। किमर्थम्? अयि भोः, भवान् देहः नास्ति, भवान् तु आत्मा अस्ति, चैतन्यम् अस्ति, भवतः जन्म मरणं किमपि नास्ति इति विचिन्त्य खड्गं स्वीकृत्य तस्य शिरः पातनीयः, स्वस्य शिरः पातनीयः इति वेदान्तज्ञानं नास्ति। वेदान्तज्ञानम् इत्युक्ते जगतः नाशाय नास्ति। किमपि अस्ति, एतत् सर्वं किम् अस्ति? सर्वं काल्पनिकम् अस्ति। अतः किं करणीयं? चौर्यं करणीयम्। अहं किं? नाहं चोरः, अहं तु चोरः नास्मि। अतः एवं व्यवहारः इति वेदांत व्यवहारः नास्ति, वेदांतिक व्यवहारः नास्ति। एवं अवबोधपूर्वकं व्यवहारः एव तत्र अपेक्षितः भवति। अतः यावत् यतो हि यावत् कालं सः भयमध्यस्थः इति चिन्तयति, भयमध्यस्थः अस्ति। किमर्थम्? अनित्यम् आत्मानं मन्यते। सः आत्मा अहं मरणं प्राप्स्यामि इति एवं यावत् कालं सः चिन्तयति। इत्युक्ते तादृशः यः बोधः अस्ति तावत् कालं भयमपि अस्ति। यावत् कालपर्यन्तं भयमस्ति तस्य कारणम् एतदेव अस्ति। तावत् सः किं करिष्यति? स्वस्य रक्षणाय किमपि किमपि करिष्यति। अतः बहूनां जिजीविषा तथा भवति। ते तदर्थं यावदपि भवतु, यावानपि धनव्ययः सर्वं कृत्वापि कथमपि जीवनम् आवश्यकं भवति इति तेषाम् अभिप्रायः भवति। एवं सः आत्मानं गोपायितुम् इच्छति इत्यर्थः। यदा तु नित्यम् अद्वैतम् आत्मानं विजानाति तद्विपरीतं स्वात्मानम् अवगतः यः सः, तदा किं भयं, कः भयं प्राप्नुयात्, कुतः कस्मात् भयं तस्य,
अतः कस्मात् कारणात् कुतः वा आत्मानं गोपायितुम् इच्छेत इत्युक्ते तत्र प्रसङ्गः एव नास्ति इति। एतद्वै तत् पूर्ववत् इत्युक्ते हे नचिकेतः यत् त्वया पृष्टं तदेतदेव तस्य उत्तरम् इति। अयमेव सः आत्मा इति। अग्रे पश्यामः। यः प्रत्यगात्मेश्वर भावेन निर्दिष्टः यः प्रत्यगात्मेन भावेन निर्दिष्टः सः सर्वात्मा इत्येतत् दर्शयति। सर्वात्मा दर्शयति। दर्शयति। यः प्रत्यगात्मा ईश्वर भावेन निर्दिष्टः। अत्र भूतभव्यस्य ईशानम् इत्यादि उक्तं खलु। अयं प्रत्यगात्मा ईशानम् अर्थात् ईशिता ईशानः ईशिता अयं परमात्मा ईशिता परमेश्वरः इति एतत् सर्वमिदुक्तं यत् निर्दिष्टं। सः सर्वात्मा सः एव सर्वेषाम् आत्मा इत्युक्ते व्यष्टिस्तरेण प्रत्येकमपि आत्मानमधिकृत्य अयम् आत्मा यदुच्यते सः आत्मा तस्य आत्मनः धर्माः तान् धर्मान् अधिकृत्य यदा अहं स्वात्मानम् अवगच्छामि व्यष्टिस्तरे अहम् इति मां स्वम् अधिकृत्य व्यवहारं करोमि। तथैव भवन्तः अपि स्वात्मानम् अधिकृत्य अहम् इति व्यवहारं कुर्वन्ति खलु। अहं भवतां कृते त्वम् अथवा भवान् भवती इति कदाचित् व्यवहारं करोमि। भवन्तः स्वात्मनः कृते अर्थात स्वस्य कृते किं व्यवहरन्ति। अहम् अहमेव अहमपि अहं भवती अपि यदा व्यवहारं करोति अहं भवान् अपि यदा व्यवहारं करोति अहं सर्वः अपि यदा स्वात्मनः स्वस्य कृते व्यवहारं करोति अहम् इति वदति। अहम् इति यदा वदति तर्हि अहं शब्दस्य किं लिङ्गम्। यदि अहं शब्दस्य स्त्रीलिङ्गम् तर्हि प्रसादः अहम् इति कथं वदेत्। यदि अहं शब्दस्य पुल्लिङ्गम् तर्हि भवती स्वात्मानम् अहम् इति कथं वदेत्। अतः अहं व्याकरणदृष्ट्या यद्यपि पुल्लिङ्गे उच्यते परन्तु अहम् इति एकस्मिन्नपि लिङ्गे नास्ति अथवा त्रिषु लिङ्गेषु अस्ति इति वक्तव्यम्। त्रिषु लिङ्गेषु अहं शब्दस्य प्रयोगः इति उच्यते अस्ति अर्थात् यस्य लिङ्गमेव नास्ति। अतः ब्रह्मणः चैतन्यस्य त्रिषु लिङ्गेषु नामानि सन्ति। चितिः स्त्रीलिङ्गे, आत्मा पुल्लिङ्गे, चेतनः पुल्लिङ्गे, ब्रह्म नपुंसकलिङ्गे, चैतन्यं नपुंसकलिङ्गे। अतः सर्वलिङ्गेषु यतोहि तस्य लिङ्गमेव नास्ति अतः प्रयोगः करणीयः चेत् किं कथमपि कुर्मः तत्र बाधा एव नास्ति। एतदर्थमेव परन्तु अयम् एव आत्मा यत् इदानीम् अहं मम देहम् अधिकृत्य चिन्तयन्नस्मि नाहं देहः। भवान् स्वदेहम् अधिकृत्य चिन्तयन्नस्ति नाहं देहः। भवती स्वदेहम् अधिकृत्य चिन्तयन्ती अस्ति नाहं देहः। एवं सर्वदेहरहितः अयं परमात्मा व्यष्टिस्तरेण यथा चिन्त्यते
तथैव समष्टिस्तरे सह एव परमात्मा ईश्वरः यत्र अहं स्वस्य नियंता तथैव सर्वजीवानामपि नियंता परमेश्वरः। सह परमेश्वरः यह ईश्वर भावेन ईश्वर रूपेण उक्तः सः निर्दिष्टः सः एव सर्वेषाम् आत्मा सर्वात्मा इति अत्र दर्शयति श्रुतिः। एकवारम् एतद्विषये किञ्चित् पश्यामः। दृष्ट्वा तदेवानुप्राविशत् अर्थात् एतस्य जगतः सृष्टिं कृत्वा निर्माणं कृत्वा पुनः एतस्मिन् जगति सः एव प्रवेशं कृतवान्। सृष्टेः पूर्वम् अद्वयः परमेश्वरः एव आसीत्। इत्युक्ते यदा सृष्टिं करोति तात्पर्यं किं? तस्मात् पूर्वं सृष्टिः नासीत्। सृष्टेः अनन्तरं तस्मिन् प्रवेशं करोति इत्युक्ते अयं परमात्मा सृष्टेः पूर्वमपि आसीत्, सृष्टिं कृतवान्, अनन्तरम् इदानीमपि अस्ति। परन्तु दृष्टिः कुत्र अस्ति? सृष्टिषु एव अस्ति, जगति एव दृष्टिः अस्ति। एतस्यां सृष्ट्यां जगति परमेश्वरः अस्ति खलु, परन्तु विचारेणैव ज्ञायते। अतः किमुच्यते? यद्यपि अयं परमेश्वरः परमात्मा इत्युक्ते सृष्टेः पूर्वमपि अद्वयः परमात्मा एव आसीत्, सृष्टेः अनन्तरम् अस्माकं हृदयेषु प्रविष्टम् इति बुद्धिगुहासु वर्तते इति उच्यते खलु उक्तम्। तदेव वर्तमाने बहिरपि यः अयं परमात्मा मयि मम बुद्धिगुहायां वर्तते, मम हृदये वर्तते, सः एव परमात्मा भवति त्वयि सर्वेषु अपि अस्ति। अतः वर्तमाने कुत्र अस्ति? बहिरपि अस्ति, अन्तः अपि अस्ति। सः एव परमात्मा इदानीम् उपाधिदृष्ट्या त्वयि मयि भवति इति उच्यते। पुनः भवान् व्यवहारं करोति, भवती व्यवहारं करोति, अहं व्यवहारं करोमि। ये जीवाः एकस्मिन् स्थाने एव तिष्ठन्ति, स्थावराः सन्ति, ते जीवाः अपि व्यवहरन्ति, तेषामपि व्यवहारः अस्ति। पर्णानि आगच्छन्ति, वर्धनं भवति, शाखाः आगच्छन्ति, पुष्पाणि आगच्छन्ति, फलानि आगच्छन्ति, बीजाः भवन्ति, बीजेषु पुनः अन्यवृक्षाणामपि उत्पत्तिः बीजेभ्यः। एवं पश्यामः चेत् सर्वेषां व्यवहारः अस्ति। तृणानि सन्ति, कतिवारं कर्तयामः, उत्पाटयामः, पुनः आगच्छन्ति, व्यवहारः सर्वेषामपि अस्ति। परन्तु अयं व्यवहारः यदि परमात्मा तस्मिन् प्रवेशं न कृतवान् स्यात् तर्हि कथं व्यवहारः सम्भवेत्? प्रवेशं कृतवान् इत्युक्ते सर्वत्र अयं परमात्मा वर्तते, तदेव वर्तमाने बहिरपि अस्ति, यः मयि मम बुद्धिगुहासु मम बुद्धिगुहायाम् इति उच्यते। तस्मादेव सर्वः व्यवहारः सम्भवति इति सिद्ध्यते। सः एव परमेश्वरः प्रत्येक प्राणिनां स्वरूपमस्ति। तदेव सर्वैकरसः सन् विभिन्नतया अवतीर्य स्वलीलाभिः उपास्यः भूत्वा सर्वजीवानां कल्याणं करोति। सः एव परमात्मा तदेव सर्वैकरसः सन्
अर्थात सर्वत्र सर्वेषु पदार्थेषु समानतया विद्यमानः। प्रतिपदार्थं स्वरूपभेदः अस्ति, प्रतिरसं रसभेदः अस्ति, तथापि ज्ञानम् एकमेव अस्ति। अतः सः एव परमात्मा सर्वैकरसः सन् विभिन्नतया अवतीर्य, अर्थात सर्वेषु कदाचित् कुत्रचित् रसरूपेण, कुत्रचित् अन्यरूपेण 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 यथा अस्माभिः अवबुध्यते, स्त्रीरूपेण पुरुषरूपेण बालकरूपेण बालिकारूपेण वृद्धरूपेण सर्वरूपेण वृक्षादिरूपेण पश्यामः चेत् विभिन्नतया सः एव परमात्मा तत्तत् रूपं प्राप्नोति। रूपं रूपं प्रतिरूपं प्रतिरूपं बभूव, एकैकं रूपं धृतवान् सः। अतः कथं स्वलीलाभिः सः एव उपास्यः भूत्वा, इत्युक्ते अहमिदानीम् उपासकः अस्मि, विष्णुः उपास्यः। विष्णुरूपेण सः एव, अथवा कदाचित् तुलसी इत्यादि वृक्षाणामपि पूजा क्रियते, तुलसी उपास्यः अभवत्, उपास्य वयम् उपासकाः। अतः उपासकः अपि सः एव, उपास्यः अपि सः एव, उपदेशकः अपि सः एव, उपदेश श्रोता अपि सः एव। यः आत्मानं बद्धः इति चिन्तयति सः सोऽपि सः एव, यः आत्मानं मुक्तः इति चिन्तयति सोऽपि सः एव, यः वदति तिष्ठतु अहं भवन्तं मोचयामि सः अपि मोचयिता अपि सः एव। बंधन रूपेण रज्जु रूपेण यत् वर्तते तदपि सः एव। अतः सः एव परमात्मा जड़ चेतनादि रूपेण यदस्ति तत् सः एव अस्ति। सर्वत्र एकरसः सन् विभिन्नतया अवतीर्य स्वलीलाभिः उपास्यः भूत्वा सर्वजीवानां कल्याणं करोति। एतान् सर्वान् अंशान् यावता सहैव सम्मेल्य नावगच्छामः तावता परमेश्वरः ब्रह्म किम् इति कदापि कदाचित् अपि नावगम्यते इत्यर्थः। पश्यतु, विलक्षणमेतत् जगत् यदा पश्यामः तदा प्रश्नाः भवन्ति, एतत् कुतः उत्पन्नं, केन रचितमिति। विचारेण ज्ञायते यत्तेन परमेश्वरेण अनन्तः शक्तिपुञ्जः यः इति, तेन परमेश्वरेण एव एतद् रचितम्। अतः सर्वत्र अनंत शक्ति पुंज रूपेण इत्युक्ते भिन्न भिन्नेषु भिन्न भिन्ना शक्तिः अस्ति। तत्सर्वशक्ति यथा अग्नौ दाहक शक्ति अस्ति, दाहकत्वं, तथैव पृथिव्यादिषु सर्वत्र तस्य पृथक् पृथक् शक्ति रूपेण यद् दृश्यते तत् पृथक् पृथक् शक्ति इत्युक्ते तदेव एका एव शक्ति पृथक् पृथक् रूपेण प्रतीयते। अतः शक्तिपुञ्जत्वेन परमात्मा एव सर्वत्र, तेन परमात्मना एव सर्वं रचितमिति। पश्यतु, यथा अग्नौ दाहिका शक्ति अस्ति, प्रकाशिका शक्ति अपि अस्ति। अग्नौ दाहिका शक्ति अस्ति, प्रकाशिका शक्ति अस्ति इति शक्तिद्वयं दृश्यते खलु। द्वयोः आधारः तु अग्निः एव। कार्यं शक्तेः दृश्यते, अर्थात दाहकत्वम् इति कार्यं, दाहकता दहनम् इति कार्यं, दहति एतदस्ति। तद कः दहति? अग्निः। अग्नेः एव कार्यं दहनमिति। अतः कार्यं शक्तेः दृश्यते। परमारोपः कुत्र क्रियते? अग्नौ। अग्निः दहति इति उच्यते। दहति शक्तिः, तत्र
दाहकत्वं यत्र वर्तते, दाहकता दहनम, परंतु किमुच्यते अग्निः दहति इति उच्यते, अग्निना दग्धः इति उच्यते, प्रकाशनमपि तथा भवति। वस्तुतः अत्र यत् अग्नेः रूपं दृश्यते तन्न अग्निः, तत्तु एकं तत्त्वं खलु परमात्मा एव इति। सर्वत्र प्रतिकणं व्याप्तं परमात्मा एव, तत् काष्ठादि माध्यमेन रूपवान् भवति, अतः अग्निः इति अस्माभिः तत्र उच्यते। अग्निः कदाचित् काष्ठादि क्रमेण तथा दृश्यते, कदाचित् न दृश्यते अपि। यथा दिने सूर्यस्य अग्निरेव भिन्न भिन्न रूपेण वस्तूनां पदार्थानां स्थितिं करोति। इदानीं तदरक्षणाय जनाः ये ग्रीष्म प्रदेशाः सन्ति तत्र उष्णयन्त्र शीतयन्त्राणि अपि स्थापयन्ति। तत्र कुत्र अग्निः दृश्यते, यथा काष्ठादिषु दृश्यते। काष्ठादिषु यथा यदि दृश्येत तर्हि जनाः बहिरेव न गच्छेयुः, सर्वत्र अग्निरिति। परन्तु अग्निः, अतः सर्वत्र प्रतिकणं व्याप्तमिति, तत् काष्ठादि माध्यमेन रूपवान् इति अस्माभिः द्रष्टुं शक्यते। दाहिका शक्तिः चेत् दाहकः, प्रकाशिका शक्तिः चेत् प्रकाशकः अग्निरिति उच्यते। एवं अग्नितः पृथक् शक्तिः न दृश्यते, शक्तितः पृथक् अग्निरपि न दृश्यते। एवमेव पश्यामः चेत् ब्रह्म परमात्म तत्त्वमपि विशेष रूपेण यावता नाभिव्यज्यते, तस्य प्रकटनं नास्ति, तावता कस्यापि दर्शनस्य विषयः परमात्मा न भवति। परमात्मा तदा एव परमात्मा इति अस्माभिः अवगम्यते यदा कुत्रचित् तस्य चैतन्यं प्रकटितं भवति। अतः एतद् विषय अस्माभिः अंतःकरणम् इत्यादि विषयमधिकृत्य पूर्वं चिन्तितमपि अस्ति। एवं कार्येण कारणम् अनुमीयते, परमात्मनः शक्तिरपि तावत् न ज्ञायते यावत् तस्य किमपि कार्यं न दृश्यते। परमात्मनः शक्तिः माया, माया अपि न दृश्यते, सापि कार्येण अनुमीयते, अतः कार्यानुमेया माया इति शास्त्रेषु उच्यते। अतः जगत् दृष्ट्वा अनुमीयते यत् परमेश्वरस्य काचित् शक्तिः यया एतत् जगत् सृष्टम् इति। तस्मादेव ईश्वरः जगतः अभिन्न निमित्तोपादान कारणम् इति उच्यते। एवं एतत् सिद्ध्यति यदेतत् संपूर्णं जगत् परमात्मनः सगुण साकार विग्रहः एव। परमात्मा विश्वात्मा इति, अंतरात्मा इति। यः परमेश्वरः सर्वस्य अंतरात्मा सः सर्वात्मा इति इदानीम् अग्रिम मंत्र द्वारा सूचयति, निर्दिशति श्रुतिः। तं मंत्रं वयमेकम् अनन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामीजी। धन्यवादः धन्यवादः। धन्यवादः स्वामी। धन्यवादः। ओम ओम। धन्यवादः स्वामीजी। ओम। प्रणमामि स्वामिन्। ओम। शुभदिनम्। ओम।
नारायण नारायण धन्योऽस्मि। बहूनां दिनानां अनन्तरम् एषा कक्षा अभवत् किल। गतपर्याये अपि निरस्ता आसीत्। बहु दीर्घम् अभवत् वा इति भवन्तः चिन्तयन्ति? कठोपनिषत् न समाप्ता एव। वर्षद्वयं वर्षद्वयं कठोपनिषदि एवं वा? समीचीनं भवति। कति वर्षेभ्यः मया सह। वाह, उत्तमं। धन्योऽस्मि। अस्माकं भाग्यमेव तद्। आधुनिककाले एतादृशयन्त्राणि भवन्ति इति कारणात् तावत् दूरात् भवन्तः सदृश महान् एवम् अस्माकं समीपे आगच्छति इति अस्माकं भाग्यः एव निश्चयेन तत्। सत्यमेव अस्ति। अस्तु, तर्हि मिलामः। मिलामः। अस्तु, अग्रे मिलामः।